रामचंद्राय जनकराज मनोहराय मामकाभीष्टदाय महितमङ्गलम् रामचंद्राय जनकराज मनोहराय मामकाभीष्टदाय महितमङ्गलम् कौसलेशाय मन्दहासदासपोषणाय वासवादिविनुत सर्वराय मङ्गलम् चंदनानु चर्चिताय हारकनकशोभिताय भूरि मङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलसदृशदेहाय चारुमङ्गलम् देवकीसुपुत्राय देवदेवोत्तमाय पावनाय सर्वमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय मण्डलावाहनाय अतुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिताय शुभगमङ्गलम् रामदासाय मृदुलहृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गशास्त्रकाय दासकोटिवन्दिताय जियरुमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गस्थापकाय दासकोटिवन्दिताय जियरुमङ्गलम् साधु संघसेवकाय सत्यसङ्कल्पाय सम्प्रदाय निष्ठवर्य जियरुमङ्गलम् रामकाव्यसेविताय रामनामकीर्तिताय रामपादपूजिताय जियरुमङ्गलम् निगमागमपोषकाय सर्वशास्त्रपारङ्गाय सर्वकार्यसाधकाय जियरुमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गस्थापकाय दासकोटिवन्दिताय जियरुमङ्गलम् श्रीवैष्णवशेखराय समस्तशोकनाशकाय भक्तिमार्गदर्शकाय जियरुमङ्गलम् उभयवेदान्तदिव्यसौन्दर्यदर्शकाय यतिपतिपथदर्शकाय जियरुमङ्गलम् रामार्यसेवकाय दिव्यकार्यसाधकाय धर्मरक्षबोधकाय जियरुमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गस्थापकाय दासकोटिवन्दिताय जियरुमङ्गलम् नारायण जियरुमङ्गलम् जियरु प्रेमरूप जियरु नामधेय मधुरगात्रशोभिताय जियरुमङ्गलम् परमहंसयोगिवर्य परमवैष्णवोत्तमाय मोक्षमार्गदर्शकाय जियरुमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गस्थापकाय दासकोटिवन्दिताय जियरुमङ्गलम् श्रीवैष्णवसम्प्रदाय वेदमार्गस्थापकाय दासकोटिवन्दिताय जियरुमङ्गलम् जियरुमङ्गलम्